भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यम् अथ द्वितीयोऽध्यायः। नारद उवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथम् श्रीकृष्ण चरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकस्मलात् पालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः। त्वं तु भक्तिप्रया तस्य सततं प्राणतोऽधिका त्वया हूतस्य भगवान् याति नीच गृहेष्वपि। सत्यादित्रियुगे बोध वैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिर्ब्रह्म सायुज्यकारिणी। इति निश्चित्य चिद्रूपः सद्रूपं त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभाम्। बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वं तदा ज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो भूधरिस्तदा मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भूमौ भक्तविपोषाय छायारूपं त्वया कृतम्। मुक्तिं ज्ञानं विरक्तिं च सह कृत्वा गता भुवि कृता द्वापरस्यान्तं महानन्देन संस्थिता। कलौ मुक्तिः क्षयं प्राप्ता पाखण्डामय पीडिता त्वयाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। अस्मृता त्वयापि चात्रैव मुक्तिरायाति याति च पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्वैव रक्षितौ। उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्च त्वम् उपायं चिन्तयाम्यहम्। कलिना सदृशः कोऽपि युगो नास्ति वरानने तस्मिन् त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मान् तिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरम्। येषां चित्ते वसेत् भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वा सुरोऽपि वा भक्तियुक्तमनस्कानाम् स्पर्शनेन प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिरहे साध्यते भक्त्या प्रमाणं तत्र गोपिका। नृणां जन्म सहस्रेण भक्तौ प्रीतिर्हि जायते कलौ भक्तिर्भक्त्या कृष्ण पुरस्थितः। भक्तिद्रोहकरा ये च ये सीदन्ति जगत्त्रये दुर्वा
दुःखमापन्नः पुरा भक्त विनिन्दकः अलम व्रतैरलम तीर्थैरलम योगैरलम मखैरलम ज्ञान कथालापैर् भक्तिरेकैव मुक्तिदा। सूत उवाच इति नारद निर्णीतं स्वमाहात्म्यं निशम्य सा सर्वां पुष्टि संयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचिद् विमुञ्चामि चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साधो मदबाधा ध्वंसिताच्छनात् पुत्रयोश्चेतना नास्ति ततो बोधय बोधय। सूत उवाच तस्यावच समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञान प्रबुध्यतां शीघ्रं रे वैराग्य प्रबुध्यताम्। वेद वेदांत घोषैश्च गीता पाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथंचिच्चोत्थितो बलात्। नेत्रैरन्वलोकन्तौ जम्भ्रन्तौ सालसाउभौ वकवत्पलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ क्षुच्छामौ तौ निरीक्ष्यैव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयं मयेति च। अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन्निति गोविन्दं स्मारयामास भार्गव। व्योमवाणी तदैवाभून् मारिषे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः। एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर तत्ते कर्मा विधास्यन्ते साधव साधुभूषण। सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धतानयो गमिष्यन्ति क्षणात् भक्ते सर्वतः प्रसरिष्यति। इत्याकाशवच स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन्। नारद उवाच अनयाकाशवाण्यापि गोपयत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयो। क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योम भाषय। सूत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य पृच्छन् मार्गे मुनीश्वरान्। वृत्तान्तः श्रूयते सर्वै किञ्चित् निश्चिन्त्यनुच्यते असाध्यं केचन प्रोचुर्दुर्ज्ञेयमिति चापरे मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिता। हाहाकारो महानासीत् त्रैलोक्ये विस्मयावह
वेद वेदांत घोषैश्च गीता पाठ विबोधितम् भक्ति ज्ञान विरागानां नोदतिष्ठत्रिकं यदा उपायो नापरोस्तीति कर्णे कर्णे जपं जना योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुं मितरैर्य मानुषे एवं ऋषिगणैः पृष्टे निर्नियोक्तं दुरासदम् ततश्चिन्तातुरसोऽथ बदरीवनमागतः तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः तावद्दर्शनं पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासान् उवाच मुनिसत्तमः नारद उवाच इदानीं भूरि भाग्येन भवद्भिः संगमो भवत् कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुता पञ्चहायन संयुक्ता पूर्वेषामपि पूर्वजा सदा वैकुण्ठनिलया हरिकीर्तन तत्परा लीलामृतरसोन्मत्ता कथामात्रैकजीविनः हरिः शरणमेवं हि नित्यं येषां मुखे वचः अतः कालसमादिष्टा जरायुष्मान् बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ हरे पुरा भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरे अशरीरगिरोक्तं यत् तत्किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरम् भक्ति ज्ञान विरागानां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेम पूर्वं प्रयत्नतः कुमारावुचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारद धन्योऽसि विरक्तानां शिरोमणिः तदा श्रीकृष्णदासानाम् अग्रणीः योगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनि घटते कृष्णदासस्य भक्ते स्थापना सदा ऋषिभिर्बहवो लोके पन्थान प्रकटीकृता श्रम साध्याश्च ते सर्वे प्रायः स्वर्ग फलप्रदा वैकुंठ साधक पंथा सातु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते शृणुष्वाद्य स्थिरचित्त प्रसन्नधे द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्याय ज्ञान यज्ञाश्च ते तु कर्म विसूचका सत्कर्म सूचको नूनं
ज्ञान यज्ञ स्मृतो बुध श्रीमद्भागवतालापः स तु गीत सुखादिभिः भक्ति ज्ञान विरागाणां तद्घोषेण बलं महत् व्रजिष्यति द्वयो कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वने कलेर्दोषा इमे सर्वे सिंहशब्दात् वृका इव ज्ञान वैराग्य संयुक्ता भक्ति प्रेम रसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति नारद उवाच वेद वेदांत घोषैश्च गीता पाठ प्रबोधितं भक्ति ज्ञान विरागाणां नोदतिष्ठत्रिकं यदा श्रीमद्भागवतालापात् तत्कथं बोधमेष्यते तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे छिन्दन्तु संशयं येनं भवन्तो मोघदर्शना विलम्बो नात्र कर्तव्यः शरणागतवत्सला कुमारावुचुः वेदोपनिषदां सारा जाता भागवती कथा अतयुत्तमा ततो भाति पृथग्भूता फलाकृति आमूलाग्रं रसस्तिष्ठन् नास्ते न स्वाद्यते यथा स भूय सम्पृथग्भूतः फले विश्वमनोहरः यथा दुग्धे स्थितं सर्पे नरस्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षूणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति पृथग्भूता च सामिष्टा तथा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्म संहितं भक्ति ज्ञान विरागाणां स्थापनाय प्रकाशितं वेदांत वेद सुस्नाते गीताया अपि कर्तरे परितापवती व्यासे मुह्यत्य ज्ञान सागरे तदा त्वया पुरा प्रोक्तं चतुश्लोक समन्वितं तदीय श्रवणात् सद्यो निर्बाधो वादरायणः अत्र ते विस्मयः केन यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःख विनाशनम् नारद उवाच यद्दर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोतु भवदुःखदवार्दितानां निःशेषशेषमुखगीतकथयकपाना प्रेम प्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्म समर्जितेन सत्संगमं च लभते पुरुषो यदा वै अज्ञान हेतु कृत मोह महान्धकार नाशं विधाय हि तदोदयते विवेकः। ओम श्री पद्म पुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये